रामभद्राय मङ्गलम् चित्तसाकेतवासाय चित्रकूटविहारिणे सेव्याय सर्वजनिना श्रीलोकाराय मङ्गलम् सौमित्रिणाय चाणक्या समराणाधिकारिणे संसेव्याय सदाभक्त्या स्वामिने मम मङ्गलम् दण्डकारण्यवासाय खड्गितामरशत्रवे गृद्धराजाय भद्राय मुक्तिदायास्तु मङ्गलम् सामरक्षवरीदत्ता फलमूलाभिलाषिणे सौलभ्यपरिपूर्णाय सत्त्वोद्युक्ताय हनुमत्समदेवाय हरीशाभीष्टदायिने वायुप्रवधनाय महाधीराय मङ्गलम् श्रीमते रघुवीराय सेतोल्लङ्घितचित्तमे हितराक्षसराजाय रणधीराय मङ्गलम् आसाद्यनगरी दिव्या अभिषिक्ताय सीतया राजाधिराजराजाय रामभद्राय मङ्गलम् आसाद्यनगरी दिव्या अभिषिक्ताय सीतया राजाधिराजराजाय रामभद्राय मङ्गलम् मङ्गलाशासनपरैः मदाचार्य पुरोगमैः सर्वैः